सप्तमी कक्षायाः रुचिरा इति पाठ्यपुस्तकस्य पञ्चमः पाठः पण्डिता रमाबाई इति। तस्य पाठस्य अभ्यासं पश्यामः। तत्रादौ अभ्यासे एकपदेन उत्तरं लिखत इति विषयकानि प्रश्नानि सन्ति। तेषाम् उत्तरं लिखामः अथवा पठामः। प्रश्नः: पण्डिता सरस्वती इति उपाधिभ्यां का विभूषिता? पाठ में पंडिता और सरस्वती इन दो उपाधियों को दर्शाया गया है। इन उपाधियों से कौन विभूषित हुआ? उत्तरं तो रमाबाई इत्येव। रमा कुतः संस्कृतशिक्षां प्राप्तवती? कुतः? यदा रमा पठन्ती आसीत् तदा शिक्षणविषये बालिकाभ्यः अधिकः अवकाशः न आसीत्। अतः पण्डिता रमाबाई स्वमातुः सकाशादेव संस्कृतशिक्षां प्राप्तवती। रमा केन सह विवाहम् अकरोत्? उत्तरं तु सुलभं। विपिनबिहारीदासेन सह रमा विवाहम् अकरोत्। कासां शिक्षायै रमाबाई स्वकीयं जीवनम् अर्पितवती? कासां? नारीणां शिक्षायै रमाबाई स्वकीयं जीवनम् अर्पितवती। रमा उच्चशिक्षार्थं कुत्र अगच्छत्? रमा उच्चशिक्षार्थम् इंग्लैण्ड् देशम् अगच्छत्। अत्र सर्वत्रापि उक्तं किम्? एकपदेन उत्तरं लिखत इति। मया तु सम्पूर्णं वाक्यम् उक्तम्। अतः भवन्तः तु केवलम् एकपदम् इंग्लैण्ड् देशं, विपिनबिहारीदासः इत्यादि नाम एव वदेयुः। वाक्यानि तु शक्यन्ते, परन्तु प्रश्नाधारेण अस्माभिः यदि वाक्यं लेखनीयं तर्हि एकपदेनैव उत्तरं दातव्यम्। अतः कानिचित् वाक्यानि दत्तानि। तेषु वाक्येषु एकस्य शब्दस्य अधः रेखा आकृष्टा। तं शब्दं स्वीकृत्य अस्माभिः सम्पूर्णस्य वाक्यस्य अन्यथा रचना कर्तव्या, येन च तद्वाक्यं प्रश्नार्थकं स्यात्। नीचे कुछ वाक्य दिए गए हैं। उन वाक्यों में एक एक शब्द के नीचे रेखा खींची गई है। उन्हीं शब्दों को लेकर के हमें नए प्रश्न बनाने हैं। प्रश्न नए नहीं, जबकि उसी वाक्य को हम ऐसा लिखेंगे, एक शब्द ऐसा डाल देंगे उन प्रश्नों में, उस वाक्य में, कि वो वाक्य क्या बन जाएगा? प्रश्न के रूप में बन जाएगा। और संस्कृत में प्रश्नार्थक शब्द होता है किम, साधारण रूप से किम। तो हम इस किम शब्द को, यह किम शब्द स्त्रीलिंग में, पुल्लिंग में और नपुंसकलिंग तीनों लिंगों में चलता है। तो हम इसके आधार पर क्या करेंगे? इन सभी वाक्यों को प्रश्नार्थक रूप में बनाएंगे। जैसे रमायाः पिता समाजस्य प्रतारणम् असहत्। रमा इति शब्दः आकारान्तः स्त्रीलिङ्गः। तस्य एव शब्दस्य षष्ठी विभक्तिः एकवचनं रमायाः इति। प्रश्नार्थकः शब्दः किम् इति। तस्य स्त्रीलिङ्गे षष्ठैकवचनं कस्याः इति। इदानीं वाक्ये रमायाः इति शब्दस्य स्थाने वयं कस्याः इति शब्दं स्थापयामः। तदा वाक्यं कस्याः पिता समाजस्य प्रतारणम् असहत् इति भवति। इदं किं जातं? प्रश्नार्थकं जातं। कस्याः पिता समाजस्य प्रतारणम् असहत इति प्रश्नः सिद्ध्यते। एवमेव
पत्युः मरणानन्तरं रमाबाई महाराष्ट्रं प्रत्यागच्छत्। अत्र वाक्ये रेखाङ्कितः शब्दः पत्युः इति। पति इति मूलशब्दः, तस्य पति इति इकारान्तस्य पुल्लिङ्गशब्दस्य षष्ठीविभक्तिः एकवचनं पत्युः इति भविष्यति। तस्य स्थाने अस्माभिः प्रश्नार्थकः किं शब्दः उपयुज्यते पुल्लिङ्गे, तस्य किं शब्दस्य एकवचनं भविष्यति, षष्ठ्यैकवचनं भविष्यति कस्य इति। तर्हि प्रश्नः, कस्य मरणानन्तरं रमाबाई महाराष्ट्रं प्रत्यागच्छत् इति भविष्यति। रमाबाई मुम्बईनगरे शारदासदनम् अस्थापयत्। अत्र मुम्बईनगरम् इति प्रथमा एकवचनं, मूलशब्दः मुम्बईनगर इति नपुंसकलिङ्गः शब्दः, तस्य षष्ठ्यैकवचनं मुम्बईनगरे इति। तस्य प्रश्नार्थकः शब्दः भविष्यति किम् इति। नपुंसकलिङ्गे किम् इत्येव प्रथमैकवचनं, षष्ठ्यैकवचनं कस्मिन्। रमाबाई कस्मिन् शारदासदनम् अस्थापयत् इति प्रश्नः भविष्यति। अत्र किञ्चित् चिन्तयामः। यदि अत्र कस्मिन् इति प्रश्नं स्थापयामः, रमाबाई कस्मिन् शारदासदनम् अस्थापयत् इति यदि प्रश्नं लिखामः तर्हि किञ्चित् विचित्रं भाति। यतः कस्मिन् इत्युक्तौ नगरे अथवा प्रकोष्ठे अथवा ग्रामे बहूनि स्थलानि आगच्छन्ति मनसि। अतः वयं प्रश्ननिर्माणसमये अपि रमाबाई कस्मिन् नगरे इति योजयितुं शक्नुमः। तदा रमाबाई कस्मिन् नगरे शारदासदनम् अस्थापयत् इति प्रश्नः भविष्यति। अत्र अव्ययरूपेणापि प्रश्नः कर्तुं शक्यते। रमाबाई कुत्र शारदासदनम् अस्थापयत्। कुत्र इति शब्दः अपि प्रश्नार्थकः एव। अतः कुत्र शारदासदनम् अस्थापयत् रमाबाई इति प्रश्नः भविष्यति। अग्रे द्वाविंशत्यधिकनवशताधिक-एकसहस्रतमे ख्रीष्टाब्दे रमाबाई महोदयायाः निधनम् अभवत्। रमाबाई महोदया इति आकारान्तः शब्दः स्त्रीलिङ्गः, तस्य पंचमी विभक्तिः एकवचनं रमाबाई महोदयायाः, षष्ठैकवचनमपि रमाबाई महोदयायाः। प्रश्नार्थकः शब्दः किम् इति, तस्य पंचमी षष्ठी एकवचनं कस्याः इति। अतः प्रश्नः द्वाविंशत्यधिक-नवशताधिक-एकसहस्रतमे ख्रीष्टाब्दे कस्याः निधनम् अभवत् इति। अत्र सर्वत्रापि वयं किंचित परिवर्तनं कर्तुमपि शक्नुमः। यतः संस्कृत भाषा में हम वाक्य को अगर घुमाकर भी लिखते हैं, अगर शब्दों को आगे पीछे भी कर देते हैं, तो भी संस्कृत में जो वाक्य सीधा लिखा जाता है कि द्वाविंशत्यधिक-नवशताधिक-एकसहस्रतमे ख्रीष्टाब्दे रमाबाई महोदयायाः निधनम् अभवत्। इसी वाक्य को हम रमाबाई महोदयायाः द्वाविंशत्यधिक-नवशताधिक-एकसहस्रतमे ख्रीष्टाब्दे जन्म अभवत्, निधनम् अभवत् इति अपि वक्तुं शक्नुमः। और इसी प्रकार से प्रश्न जब करेंगे तो कस्याः द्वाविंशत्यधिक-नवशताधिक-एकसहस्रतमे ख्रीष्टाब्दे निधनम् अभवत् ऐसा भी बोल सकते हैं, और ऐसा भी कि द्वाविंशत्यधिक-नवशताधिक-एकसहस्रतमे ख्रीष्टाब्दे कस्याः निधनम् अभवत्। अधुना एतावदलं। धन्यवादाः।